ओम श्री दुर्गायै नमः। श्री दुर्गा अष्टोत्तर शतनाम स्तोत्रम। ईश्वर उवाच शतनाम प्रवक्ष्यामि शृणुष्व कमलानने यस्य प्रसादमात्रेण दुर्गा प्रीता भवेत् सती। ॐ सती स्वाद्धि भवप्रीता भवानी भवमोचनी आर्या दुर्गा जया साध्या त्रिनेत्रा शूलधारिणी पिनाकधारिणी चित्रा चंडघंटा महातपा मनोबुद्धि अहंकारा चित्तरूपा चिता चिति सर्वमंत्रमयी सत्ता सत्यानंद स्वरूपिणी अनंता भाविनी भाव्या भव्या भव्या सदा गतिः शाम्भवी देवमाता च चिंतारत्नप्रिया सदा सर्वविद्या दक्षकन्या दक्षयज्ञ विनाशिनी अपर्णा अनेकवर्णा च पाटळा पाटळावती पटांबर परिधाना कळा मंजिर रंजिनी अमेय विक्रमा क्रूरा सुंदरी सुरसुंदरी वनदुर्गा च मातंगी मतंग मुनिपूजिता ब्राह्मी माहेश्वरी चंद्री कौमारी वैष्णवी तथा चामुंडा चैव वाराही लक्ष्मीश्च पुरुषाकृतिः विमलोत्कर्षिणी ज्ञाना क्रिया नित्या च बुद्धिदा बहुळा बहुळ प्रेमा सर्ववाहन वाहना निशुंभ शुंभहननी महिषासुरमर्दिनी मधुकैटवहन्त्री च चण्डमुण्ड विनाशिनी सर्वासुर विनाशा च सर्वदानवघातिनी सर्वशास्त्रमयी सत्या सर्वास्त्रधारिणी तथा अनेक शस्त्रहस्ता च अनेकास्त्रस्य धारिणी कुमारी चैककन्या च कैशोरी युवती यतिः अप्रौढा चैव प्रौढा च वृद्धमाता बलप्रदा महोदरी मुक्तकेशी घोररूपा महाबला अग्निज्वाला रौद्रमुखी कालरात्रि तपस्विनी नारायणी भद्रकाली विष्णुमाया जलोदरी शिवदूती कराळी च अनंता परमेश्वरी कात्यायनी च सावित्री प्रत्यक्षा ब्रह्मवादिनी जयिदं प्रपठते नित्यं दुर्गा नाम शताष्टकं नासाध्यं विद्यते देवी तीषु लोकेषु पार्वती धनं धान्यं सुतं जायां हयं हस्तिनमेव च चतुर्वर्गं तथा चान्ते लभेन्मुक्तिं च शाश्वतीम् कुमारीं पूजयित्वा तु धात्वा देवीं सुरेश्वरीं पूजयेत् परया भक्त्या पठेन्नाम शताष्टकम् तस्य सिद्धिर्भवेद्देवी सर्वैः राजनो दासतां जाति राज्यश्रियं वाप्नुयात् गोरचनालक्तकुङ्कुमेन सिन्दूरकर्पूरमधुत्रयेण विलिख्य यन्त्रं विधिना विधिज्ञो भवेत् सदा धारयेत् पुरारिः। भौमवास्यानि सामग्रे चन्द्रे शतभिसाङ्गते विलिख्य प्रपठते स्तोत्रं स भवेत् सम्पदां पदम्। श्री विश्वसारतन्त्रे दुर्गा अष्टोत्तर शतनाम स्तोत्रम्। ॐ शान्तिः ॐ शान्तिः ॐ शान्तिः।